श्रोताओं, पितृगण और पितृपक्ष का हिंदू धर्म में बहुत ही विशेष महत्व होता है। पितृपक्ष ही वह समय है जब हमारे पितृ हमारे आसपास सूक्ष्म रूप से मौजूद होते हैं और हमारे द्वारा किए गए श्राद्ध कर्म, तर्पण, ब्राह्मण भोज इत्यादि को ग्रहण करते हैं और प्रसन्न होकर हमें आशीर्वाद देते हैं। शास्त्रों का मत है कि इस संसार में ऐसी कोई भी इच्छा नहीं है जिसकी पूर्ति पितृगण प्रसन्न होने पर न कर सकें, और इसी कारण से हम सभी श्राद्ध पक्ष में तर्पण इत्यादि कार्य करके अपने पितरों को प्रसन्न करते हैं। आज की इस वीडियो में हम मार्कंडेय पुराण में वर्णित रुचि नामक महात्मा के द्वारा लिखित रुचिस्तव नामक स्तोत्र का पाठ करेंगे। जब महात्मा ने इस स्तोत्र को अपने पितरों को सुनाया था, तब पितृगण प्रसन्न होकर उनसे बोले कि जो भी मनुष्य इस स्तोत्र से भक्ति पूर्वक हमारी स्तुति करेगा, उसके ऊपर हम सभी संतुष्ट होकर मनवांछित भोग तथा उत्तम आत्मज्ञान प्रदान करेंगे। जो निरोग शरीर, धन और पुत्र पौत्र आदि की इच्छा करता हो, वह सदा इस स्तोत्र से हम लोगों की स्तुति करे। यह स्तोत्र हम लोगों की प्रसन्नता बढ़ाने वाला है। जो श्राद्ध में भोजन कराने वाले श्रेष्ठ ब्राह्मणों के सामने खड़ा होकर भक्ति पूर्वक इस स्तोत्र का पाठ करेगा, उसके यहाँ स्तोत्र श्रवण के प्रेम से हम सभी निश्चित ही उपस्थित होंगे और हमारे लिए किया हुआ श्राद्ध भी निसंदेह अक्षय होगा। श्राद्ध में इस स्तोत्र के पाठ से श्राद्धकर्ता हमारी तृप्ति करने में समर्थ होगा, हमें सुख देने वाला होगा। और हमें सुख देने वाला यह स्तोत्र हेमंत ऋतु में श्राद्ध के अवसर पर सुनाने से हमें 12 वर्षों के लिए तृप्ति प्रदान करता है। इसी प्रकार शिशिर ऋतु में इस स्तोत्र का पाठ करने से हमें 24 वर्षों तक तृप्ति प्रदान करता है। बसंत ऋतु के श्राद्ध में सुनाने पर यह 16 वर्षों तक तृप्ति कारक होता है तथा ग्रीष्म ऋतु में पढ़े जाने पर भी यह उतने ही वर्षों तक तृप्ति का साधक होता है। हे रुचि, शरद काल में भी श्राद्ध के अवसर पर यदि इस स्तोत्र का पाठ किया जाए तो यह हमें 15 वर्षों के लिए तृप्ति प्रदान करता है। जिस घर में यह स्तोत्र सदा लिख कर रखा जाता है या इसका प्रतिदिन श्रवण किया जाता है, वहाँ श्राद्ध करने पर हमारी निश्चय ही उपस्थिति होती है। अतः हे मुनि, श्राद्ध में भोजन कराने वाले ब्राह्मणों के सामने तुम्हें यह स्तोत्र अवश्य सुनाना चाहिए। तो मित्रों, इस प्रकार हमारे पितृगण रुचि को यह बातें बताकर अंतर्ध्यान हो गए। तो आइए हम सभी अपने पितरों को प्रसन्न करने के लिए इस स्तोत्र का कम से कम 7 बार पाठ करते हैं। अथ श्री रुचिर्वाच स्तोत्रम्। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इद्रिदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इद्रिदानी च नेतारो दक्षमारी च योस्तथा। सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा ता नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इदृदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा ता नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इदृदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा ता नमस्याम्यहं सर्वान् पितृनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षयस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इद्रिदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इद्रिदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। अर्चितानां मूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इद्रिदानी च नेतारो दक्षमारी च योस्तथा सप्तर्षीणां तथान्यस्यां ता नमस्यामि कामदान्। मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रं सोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सुदधावपि। नक्षत्राणां ग्रहाणां च वायुन्योर्भसस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत् एतद् शेषतः। ये तु तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः। इति श्रीरुचिवाच स्तोत्रम्।